नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमामवक्तारम् अवधूतारम् अवदातारम् अवधातारम् अवानुचाः नमो शिष्याम् अवपश्यातातौ पुरस्तातौ त्रातातौ दक्षिणातातौ चोद्वातातौ अद्धरातातौ सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयस्त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दात् द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्त्वज्जायते सर्वं जगदिदं त्वत्त्वतिष्ठति सर्वं जगदिदं त्वयैलमिष्यति सर्वं जगदिदं त्वया प्रत्ययति त्वां भूमिरापो नलो नीलो नमः त्वं चत्वारि वक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं मूलाधारस्थितोषि नित्यं त्वं शक्तित्रयात्मका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्त्वं गणादिपूर्वमुच्चार्यं वर्णादि तदनन्तरमनुस्वारप्रतरार्धेन्दुलिस्दम् तारेण रुद्धम् एतत्तौ मनुस्वरूपं ककार पूर्वरूपमकारो मध्यमरूपमनुस्वारं चान्तरूपम् इन्दुरुद्धमरूपं नादस्सन्नानं सहिता सन्धि शैषा गणेश विद्या गणकर्षेणि चतुर्गायत्री छन्द गणपतिर्देवतां गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं वासिमुङ्गूषधारिणं रथं च वर्धम् हस्ते